अंशत्रयम् अस्ति तत्र प्रथम द्वितीय तृतीय इति 12 सार्धद्वादशवादनपर्यन्तं यः समयः भवति तत् समयाभ्यन्तरे वयम् एकं रौण्ड् कर्तुं वयं प्रयत्नं कुर्मः। तदा अहं भवन्तः अपि मया सह धावनं कुर्वन्तु इति प्रथममेव अहं वदामि। तत्र पूर्णध्यानेन उपविशतु, किञ्चित् मया सह, कारणं महान् विषयः तदेव घण्टात्रये मया उपस्थापनीयम् इति वस्तुतः एकः भीमपराक्रमः करणीयः भवति। भीमपराक्रमस्य इंग्लिश भाषायां हर्कुलियन् टास्क् इत्युच्यते। हर्कुलियन् टास्क् इत्यस्य संस्कृतपरिभाषा अनुवादः अस्ति भीमपराक्रमः इति। तर्हि अहं किञ्चित् भीमपराक्रमं कर्तुं प्रयत्नं करिष्यामि। अहं चिन्तयामि ह्यस्तन सर्वे अस्माकं शिबिरार्थिनः सद्य उपस्थिताः सन्ति इति मन्ये। अहम् एतत् पीपीटी माध्यमेनैव अहं करिष्यामि। तत्र इदानीं अस्तु, भवन्तः दृश्यन्ते, मम स्क्रीन् शेर् द्रष्टुं शक्नुवन्ति खलु? आं महोदय, सम्यक् दृश्यते। रैट्, भवते स्वागतं। लकारप्रकरणम् इति विषयः तत्र एवमस्ति। अत्र ज्ञातव्याः अंशाः के? अत्र ज्ञातव्याः विषयाः नाम को नाम लकारः, लकारः इति रूपं कथं सिद्ध्यति, लकाराः कति सन्ति, लकाराः केषु अर्थेषु प्रयुज्यन्ते, लकारस्य स्थाने के प्रत्ययाः भवन्ति। वस्तुतः लकारः इति किमर्थम् उच्यते इत्युक्ते तदेकः पारिभाषिकः शब्दः अस्ति। कालवाचकानां, भाववाचकानां एवं पारिभाषिकः शब्दः भवन्ति। वर्तमानकाले अयं लकारः, भूतकाले अयं लकारः, भविष्यकाले अयं लकारः इति। तत्र लकारः इति किमर्थम् इत्युक्ते तत्र सर्वं लट् लिट् इत्यादि, तदहम् अनन्तरं भवन्तं दर्शयामि। एते अंशाः वस्तुतः अस्माकम् अध्ययनस्य मुख्यविषयाः अद्य। को नाम लकारः, लकारः इति रूपं कथं सिद्ध्यति तद् अग्रे अहं तत्र प्रदर्शयामि। लकाराः कति सन्ति, लकाराः केषु अर्थेषु प्रयुज्यन्ते, लकारस्य स्थाने के प्रत्ययाः भवन्ति इति अस्माकम् अद्यतनचर्चायाः विषयः। प्रथमं वयं लकाराः कति सन्ति इति वयं पश्यामः। लकाराः सन्ति 10 लकाराः सन्ति। तद् भवन्तः द्रष्टुं शक्नुवन्ति। लट्, लिट्, लुट्, लृट्, लेट्, लोट्, लङ्, लिङ्, लुङ्, ऋङ् इति 10 लकाराः भवन्ति। एतत् सर्वं वस्तुतः साङ्कल्पिकं पारिभाषिकाः शब्दाः। वस्तुतः एतेषां शब्दानां प्रयोगः कदापि न भवति। एतत् सर्वं व्याकरणस्य अवगमनाय कश्चन सङ्केतः। एषः सङ्केतः भवन्तः प्रथमम् एतत् जानन्तु। भाषायां व्याकरणमिति भाषायाः उत्तमप्रयोगाय एतत् सर्वं तस्य पारिभाषिक किं वदामः, यदा भाषायां यदा वयं सङ्गणकं पश्यामः, मोनिटर् अनन्तरं तस्य यूपीएस् भवति। यदा यूपीएस् इति व्याकरणं भवति, मोनिटर् इति प्रयोगभाषा भवति। तद् वस्तुतः दर्शनयोग्या कम्युनिकेटिव् तद् भवति। परन्तु एतत् सर्वम् अस्माभिः ज्ञातव्यं। तर्हि पश्यन्तु, लकाराः 10। लट्, लिट्, लुट्, लृट्, लेट्, लोट्, लङ्, लिङ्, लुङ्, ऋङ् इति 10 लकाराः। पश्यतु तत्र वयं स्वरान् पश्यामः। तत्र कथं भवति, एवमस्ति। तत्र प्रथमं लकारं लट् इति अस्ति। तत्र एकः ल इति वर्णः, तदनन्तरम् एकः स्वरः अकारः, तदनन्तरम् एकः टकारः। एतद् मिलित्वा लट् इति भवति। यदा अकारः, पुनः पश्यतु अत्र इकारः, लकार ल इ ट, लिट् इति भवति। तदनन्तरं पुनः ल उ ट इति लुट् इति भवति। ल र ट लृट् इति भवति। ल ए ट लेट् इति भवति। ल ओ ट लोट् इति भवति। इत्युक्ते टकारयुक्त अ इ उ र ए ओ 6 लकाराः क्रमशः भवति। लट्, लिट्, लुट्, लृट्, लेट्, लोट् इति भवति। एते लकाराः वस्तुतः व्याकरणशास्त्रे टित् लकाराः इत्युच्यन्ते। इत्युक्ते तत्र एतौ 2 वर्णौ, कौ वर्णौ,
अकारः टकारः इकारः टकारः उकारः टकारः ऋकारः टकारः एकारः टकारः ओकारः टकारः एते वर्णाः लुप्यन्ते एते वर्णाः लुप्यन्ते एतत् केवलं ल ल ल ल ल ल ल इति दृश्यते तद् अवशिष्यते अन्यत् लुप्यते तदेव टित् इति वदति भवन्तः जानन्ति यदा तत्र व्याकरणशास्त्रे सामान्यतः एवं लुप्यन्ते तस्य इत् वर्णाः इत्युच्यन्ते तेषां नाम किमस्ति ये लुप्यन्ते तेषां नाम इत् वर्णाः इति भवन्ति इत् वर्णाः इत् इति एति इति इत् ते वर्णाः निर्गच्छन्ति ते वर्णाः तत्र न भवन्ति ते निर्गच्छन्ति ते कमपि अर्थं वा कमपि विषयं सूचयित्वा ते स्वयं निर्गताः भवन्ति ते स्वयं निर्गताः भवन्ति तेन कारणेन ते वर्णाः इत् वर्णाः इत्युच्यन्ते अत्र सर्वत्र टकारः इत् अस्ति अत्र सर्वत्र टकारः इत् अस्ति लट् लिट् लुट् लुट् लेट् सर्वत्र टकारः इत् अस्ति तेन कारणेन एते लकाराः टित् लकाराः इत्युच्यन्ते यदि टकारः इत् भवति चेत् टित् टकारः इत् भवति चेत् टित् तर्हि एते लकाराः टित् लकाराः उच्यन्ते टित् लकाराः एतत् किञ्चित् मनसि स्थापयन्तु कारणम् एतत् अग्रे अस्माकं लाभाय भवेत् तर्हि व्याकरणे लकाराः द्विधा भवन्ति एकया दृष्ट्या व्याकरणदृष्ट्या टित् लकाराः ङित् लकाराः ङित् लकाराः अपि भवन्ति तदहं दर्शयामि इदानीं षड् लकाराः अत्र आगताः इदानीं नेक्स्ट् पश्यतु इतोपि षड् लकाराः के भवन्ति लङ् लिङ् लुङ् लृङ् अत्र तु अधिकं विवरणं कर्तव्यं नास्ति किमर्थं भवन्तः जानन्ति अत्र तु पश्यतु अ ङ इ ङ उ ङ ऋ ङ इति अस्ति तर्हि एते अत्र सर्वत्र अन्तिमवर्णः ङकारः ङ ङ ङ तर्हि एते वर्णाः ङकारः इत् भवति इति कृत्वा एते लकाराः ङित् लकाराः इति उच्यन्ते सो आहत्य दशलकाराः दशलकारेषु षड् लकाराः टित् लकाराः चत्वारः लकाराः ङित् लकाराः भवन्ति तर्हि अत्र इदानीम् एतदपि ज्ञातम् अग्रे गच्छामः पश्यतु एतस्य अहम् एकम् अट् ए ग्लान्स् वयं पश्यामः किमर्थं लकारः इत्युच्यते लकारः इति सर्वत्र लकार ल वर्णः सर्वत्र अस्ति तर्हि ल प्लस् कार लकार तद् वदामि अहं कथमिति यदा लकाराः इति पश्यतु अत्र टित् लकारः अपि भवति ङित् लकारः अपि भवति टित् लकाराः के लट् भवन्तः पठन्ति भवन्तः एकवारं पठन्तु टित् लकाराः के भवन्ति लट् लिट् लिट् लुट् ऋट् लोट् लेट् आम् इदानीम् अग्रे भवन्तः पठेयुः अहं केवलं दर्शयामि अहं न्यूनं वदामि भवन्तः वदेयुः ङित् लकाराः के लङ् लिङ् लिङ् लुङ् लृङ् इति आहत्य कति लकाराः जाताः दशलकाराः जाताः इदानीं वयं पश्यामः लकारः इति किमर्थं वदति लकारः इति किमर्थं वदति इति प्रश्नः तर्हि अत्र लिखितं भवन्तः पश्यन्तु अत्र दशसु लकारेषु केवलं ल इत्येव वर्णः शिष्यते ल इत्येव वर्णः शिष्यते ततः वर्णात्कारः इति कश्चन नियमः अस्ति व्याकरणशास्त्रे यदा वयम् उच्चारणं कुर्मः यदा अ इति वक्तुं न शक्यते अकारः इकारः उकारः एवं सामान्यतः वर्णानाम् अवबोधनं भवति वर्णान् अवबोधयितुं तेन सह कार इति प्रत्ययमपि योजयति तद् महाभाष्ये उक्तं वर्णात्कारः इति नियमः वर्णात्कारः वयम् अकार इति वदामः इकार इति वदामः उकार इति वदामः ककार शकार टकार कार इति कुतः आगतं कार इति किं कार इति एतदस्ति वर्णात्कारः इति नियमः वर्णात् वर्णात् इत्युक्ते अकार इकार उकारादि वर्णात् कारः इति एक उक्ति अस्ति तद् उक्ति अनुसारम् अत्र ल वर्णात् कार प्रत्ययः भवति ला इति वर्णात् कार प्रत्यये कृते लकारः इति निष्पद्यते लकारः इति एवं तत्र रूपं भवति एतत् पश्यतु अत्र अधः दर्शितमस्ति लट् इति अस्ति अत्र टकारस्य लोपः भवति
अकारस्य लोपः भवति अवशिष्यते ल ल प्लस कार लकार लिट् मध्ये भी एवमेवं भवति तकारः लुप्यते इकारः लुप्यते लकारः अवशिष्यते लिट् भवति तर्हि अत्रापि लकारः तेन कारणेन एतेषु दशसु लकारेषु अपि एवमेवं भवति केवलं ल इति अवशिष्यते अन्यवर्णौ लुप्यन्ते अन्यवर्णाः लुप्यन्ते तेन कारणेन एतस्य उच्चारणं लकारः इति एतस्य नाम अर्थात् एतदेकः पारिभाषिकः शब्दः लकारः इति तस्य नाम लकारः इति तस्य नाम भवति तर्हि इदानीं लकार इति शब्दः कथं निष्पन्नः इति वयम् अवगन्तुं शक्नुमः इदानीं लकारः इति कथं निष्पन्नः व्याकरणशास्त्रे लकारः इति बहु प्रसिद्धं यदा व्याकरणस्य प्राथमिक अभ्यासे सर्वे पृच्छन्ति अयं कः लकारः इति तर्हि एवं लकारः इति शब्दः निष्पन्नः लकारार्थः लकाराणां सर्वेषामपि लकाराणाम् अहम् उक्तवान् लकाराः दश तत्र कथं भवति केचन लकाराः कालवाचकाः लकाराः केचन लकाराः भाववाचकाः लकाराः तद् अवगन्तुम् एकः सरलश्लोकः अस्ति अत्र पश्यन्तु लट् वर्तमाने लेट् वेदे भूते लुङ् लङ् लिटस्तथा विद्याशिशोस्तु लिङ् लोटौ लुट् लृट् लृङ् च भविष्यति इति अस्ति अर्थात् एकैकस्य लकारस्य प्रयोगः कस्मिन् कस्मिन् अर्थे भवति इति अत्र दत्तमस्ति भवन्तः एकवारम् एतं श्लोकं पठितुं प्रयत्नं कुर्वन्ति वा लट् वर्तमाने लेट् वेदे भूते लुङ् लङ् लिटस्तथा विद्याशिशोस्तु लिङ् लोटौ लुट् लृङ् च भविष्यति प्रथमबोध कस्मिन् अर्थे कः लकारः इति वर्तमानकाले कः लकारः लट् लकारः यदा भवति भवति इत्यादि रूपाणि वेदे लेट् लकारः तस्य लोके प्रयोगः नास्ति यदा संस्कृते अपि भाषा द्विधा लौकिकं संस्कृतं वैदिकं संस्कृतं लौकिकं संस्कृतम् इत्युक्ते यद् वयं वदामः यदा रामायणकालखण्डात् आरभ्य यत् संस्कृतम् अस्ति तद् लौकिकं संस्कृतम् अथवा क्लासिकल संस्कृत इति उच्यते वैदिकं संस्कृतम् इति वेदे उपनिषत् पर्यन्तं या भाषा प्रयुक्ता अस्ति सा भाषा वैदिकं संस्कृतं तयोः द्वयोः मध्ये व्याकरणे बहु भेदः अस्ति तर्हि अयं लकारः लेट् लकारः केवलं वेदे एव भवति लौकिक व्याकरणे तस्य प्रयोगः नास्ति तर्हि वेदे लेट् इदानीं भवन्तः वदन्तु भूतकाले के लकाराः भवन्ति लुङ् लकारः लङ् लकारः लिट् लकारः च किं भवति कस्मिन् अर्थे भवति भूतकालं दर्शयति इदानीं विधिर् इति अनन्तरम् आशिष् इति लकार भाववाचक लकाराः कौ विधि आशिष लिङ् लकारः लोटौ लिङ् लकारः इति एकमस्ति विद्याशिशोस्तु लिङ् तदनन्तरं पुनः लिङ् लोटौ इति लोट् लकारः विधि अनन्तरं आशीर्लिङ्ग विधिलिङ्ग इति तत्र द्विधा भवति आशीर्लिङ्ग विधिलिङ्ग तदग्रे अहं वदामि अनन्तरं भविष्यत्काले किं भवति भविष्यत्काले अस्ति तर्हि विद्याशिशोस्तु लिङ् लोटौ लुट् लिङ् लोट् लुट् इति त्रयः लकाराः तदनन्तरं पुनः लृट् लकारः लुट् लकारः लृट् लकारः लृङ् लकारः एतत् त्रयमपि भविष्यत्यर्थे भवति तत्र लृङ् लकारस्य किञ्चित् वैशिष्ट्यमस्ति तदहं समयानुगुणं भवतां पुरतः उपस्थापयामि इदानीं केवलं भविष्यति इत्यर्थे वयं स्वीकुर्मः तस्य किञ्चित् वैशिष्ट्यम् अहं यदा समयानुगुणं यदा लृङ् लकारस्य विवरणम् अहं करिष्यामि तस्मिन् सन्दर्भे अहं वदामि तर्हि पुनरेकवारम् एतं श्लोकं वयं पठामः कृपया भवन्तः पठन्तु लट् वर्तमाने लेट् वेदे भूते लुङ् लिटस्तथा
विद्याशिशोस्तु लोटौ लुट् लृट् लृञ्च भविष्यति इति एकस्य सामान्यविवरणम्। इदानीं वयं पश्यामः, इदानीम् एकैकं लकारं वयं पश्यामः। यदा लट् लकारः, तत्र लट् लकारः इत्यस्य उपरि अहम् एक अनुनासिकं दत्तवान् अस्मि। तद् एकं व्याकरणदृष्ट्या दत्तमस्ति। सामान्यं भवन्तः पुस्तकेषु पश्यन्ति चेत् लट् इत्येव दृश्यते, तत्र अनुनासिकचिह्नं न दृश्यते। तद् बुद्ध्या अहं कृतवान्, कारणं तत्र अनुनासिकः अकारः अस्ति, तत्र लकारोत्तर अकारः अनुनासिकः अकारः, अनुनासिकः अकारः अस्ति इति कृत्वा तस्य लोपः भवति, अनन्तरं टकारः अपि लोप्तः भवति। इति सर्वत्र अग्रेपि अहम् अनुनासिकचिह्नं दत्तवान् अस्मि, तद् बुद्ध्या दत्तवान् भवतः अवगमनाय। वस्तुतः मुद्रितपुस्तकेषु तथा न दृश्येत। तेन कारणेन भवन्तः अग्रे कुत्रचित् पुस्तकं पश्यति, तत्र अनुनासिकः नास्ति, तर्हि एवं न चिन्तनीयम्, अरे अरे पुस्तके मुद्रणदोषः अस्ति इति। प्रतिज्ञानुनासिक्याः पाणिनीयाः इति कश्चन नियमः। पाणिनेः शिष्याः, पाणिनपरम्परायां ये सर्वे, तत्र अनुनासिकचिह्नस्य आवश्यकता नास्ति अस्माकं कृते। तद् वस्तुतः गम्यमानमस्ति। गम्यमानम् इत्युक्ते अण्डर्स्टुड् इत्यर्थः। गम्यमानशब्दस्य कः अर्थः? अण्डर्स्टुड् इति वयं वदामः, तद् अण्डर्स्टुड् अस्ति। तेन कारणेन तत्र मुद्रितपुस्तकेषु न भवति, परन्तु पठनकाले अवगमनाय अहं तत् केवलं तत्र स्थापितवान् अस्मि, भवतां केवलम् अवगमनाय। इदानीं वर्तमानार्थे तत्र विवरणमस्ति, पश्यतु। आरब्धायाः क्रियायाः समाप्तिपर्यन्तः यः कालः सः वर्तमानकालः। वर्तमानकालः इत्युक्ते किं भवति? या कापि क्रिया आरब्धा, आरब्धायाः क्रियायाः समाप्तिपर्यन्तः यः कालः। यदा एक क्रिया आरभ्य यदा पचति, पचति इत्युक्ते यदा यदा वयं तण्डुलं तण्डुलान् ओदनं पचति इति अस्ति, तर्हि ओदनं पचति इत्यस्य किमस्ति? तण्डुलं स्वीकृत्य प्रक्षालनं कृत्वा तत्सर्वं पात्रे स्थापयति, तत् चुल्लिकायाः उपरि स्थापयति, तदनन्तरं तस्य पाकः भवति इति सः पूर्णकालः। या क्रिया आरब्धा सा क्रिया यदा समाप्ता भवति तावत्पर्यन्तम् आरब्धायाः क्रियायाः समाप्तिपर्यन्तः यः कालखण्डः सः वर्तमानकालः इति तत्र दत्तमस्ति। तद् चार्ट् द्वारा क्रियायाः आरम्भः अनन्तरं क्रियायाः समाप्तिः, तन्मध्ये यः कालखण्डः भवति सः कालखण्डः वर्तमानकालः। तर्हि वर्तमानकाललक्षणं भवन्तः एकवारं वदन्तु। आरब्धायाः क्रियायाः समाप्तिपर्यन्तः कालः सः वर्तमानकालः इति। तत्र वयं किञ्चित् उदाहरणं पश्यामः। पश्यतु, किञ्चित् भवन्तः पठितुं प्रयत्नं कुर्वन्ति वा? यथा बालकः पठति, पठनक्रिया कदाचित् भूतकाले आरब्धा किन्तु एतावता समाप्ता सा चलन्ती एव वर्तते, अतः पठति इति वर्तमानकालिका इति उच्यते। वर्तमानकालस्य प्रयोगे भविष्यति। पश्यतु, कार्यं तु किञ्चित् पूर्वमेव आरब्धं स्यात्। पठनक्रिया स पठति, सः बालकः पठति, पठनक्रिया कदाचित् भूतकाले आरब्धा, किन्तु एतावता सा न समाप्ता, तत् चलति, अनुवर्तते। तर्हि सा प्रचलन्ती एव वर्तते, सा क्रिया प्रचलन्ती एव वर्तते। प्रचलन्ती शब्दं स्मरतु, ह्यः वयं पठितवन्तः। प्रचलन्ती इति शब्दः शत्रुप्रत्ययः स्त्रीलिङ्गे, प्रचलन्ती एव वर्तते, अतः पठति इति वर्तमानकालिकक्रिया इति उच्यते। वर्तमानकालार्थे लट् लकारस्य प्रयोगः भवति स्पष्टम्। अग्रे लिट् लकारः। लिट् लकारः नाम किं भवति? लिट् लकारः इत्युक्ते यः कालः अस्माकम् इन्द्रियैः न साक्षात्कृतः। लिट् लकारस्य प्रयोगः कदा भवति? परोक्षे लिट् इत्युच्यते, परोक्षभूतकालः। परोक्षभूतकालः इत्युक्ते तद् इन्डैरेक्ट् भवति। अर्थात् वयं डैरेक्ट् यः कालः अस्माकम् इन्द्रियैः न साक्षात्कृतः, सः कालः
परोक्षकालः इत्युच्यते। यदा प्रत्यक्षकालः परोक्षकालः, प्रत्यक्षकालः इति डैरेक्ट् वयं यत् पश्यामः, परोक्षकालः इति इन्द्रियैः अस्माभिः न साक्षात्कृतः, सः कालः परोक्षकालः इत्युच्यते। परोक्षकालार्थे यदा रामायणकालः वा पुरातनविषयाः वा भवन्ति, वयं न जानीमः, वयं न साक्षात् न दृष्टवन्तः, तर्हि तादृश परोक्षकालार्थे भूते लिट् लकारस्य प्रयोगः भवति। श्रूयते श्रूयते महोदय। महोदय बेग् गतवान् वा चन्द्रशेखरजी? आगच्छेत् शीघ्रमेव किञ्चित्। तर्हि वर्तमानकाले लट् इति महोदयेन यदुक्तं तत् कदाचित् किं भवति, ओ इदानीं किञ्चित् पूर्वमेव जलम् आनयति इति उदाहरणं। महोदय क्षम्यतां क्षम्यतां। अहं भारते उपविशामि, अमेरिकाराष्ट्रे नास्मि। भारते सर्वं भवति, मध्ये मध्ये एषा समस्या तु भवति एव। चिन्ता नास्ति महोदय। न भवतापि चिन्तां न कुर्वन्तु, अहं सत्वरं, मम हस्ते द्वित्रि आप्शन् सन्ति, एकत्र न्यूनं कष्टं भवति चेत् अहम् अपरम् आप्शन् स्वीकृत्य सत्वरम् आगमिष्यामि। मम हस्ते अहं द्वित्रि आप्शन् स्थापयित्वा एव उपविष्टः, एकं फेल् भवति चेत् अपरं स्वीकृत्य अहम् आगच्छामि, चिन्ता नास्ति, केवलम् एकनिमेषः मह्यं देयः, तावदेव। अस्तु, तर्हि अत्र पश्यतु, रामः वनं जगाम, रामः वनं जगाम, गच्छति, गच्छति इत्यस्य भूतकालः जगाम, गच्छति इति वर्तमानकाले, जगाम इति। अत्र पश्यतु, रामः वनं जगाम इति अस्माकम् इन्द्रियैः साक्षात्कृतः विषयः नास्ति। रामः गतवान् इति केवलं वयं श्रुतवन्तः। अपरम् उदाहरणं पश्यतु, शिवराजः अफ्सल् खानं जघान, हन्ति, हन्ति मारयति इत्यर्थे, जघान इति मारितवान् इत्यर्थः, मारितवान्। तर्हि शिवराजः अफ्सल् खानं जघान, तर्हि अत्र उदाहरणद्वयं लिट् लकारं दर्शयति। अत्र लिट् लकारस्य एवमस्ति, परोक्षभूतकालम् अत्र वयं पश्यामः। अर्थात् उभयमपि, यदा शिवाजी महाराजः अफ्सल् खानं जघान, तत् प्रत्यक्षं नास्ति, इन्द्रियैः न साक्षात्कृतः, सः कालः परोक्षकालः। यथा पश्यतु, अपरम् एकं पश्यतु, भवन्तः पठन्तु, किमस्ति उदाहरणं तत्र? हनुमान् लिलेख, परोक्षभूतकालः, ज्ञानेश्वरीं लिख। भवन्तः तस्य दहति, दहति इति वर्तमानकालक्रिया, तस्य भूतकाले ददाह लिट् लकारे। अनन्तरं ज्ञानेश्वर महाराजः लिलेख, लिखति इत्यस्य भूतकालः। इदानीं पश्यतु, किञ्चित् भविष्यकालविषये पश्यामः। भविष्यकालः द्विधा, भविष्यकालः द्विधा भवति। एकं तु सामान्यभविष्यकालः, अपरं तु अनद्यतनभविष्यकालः, अनद्यतनभविष्यकालः इति। तत्र पश्यतु, तत्र न विद्यते अद्यतनं यस्मिन् तद् अनद्यतनम्, अनद्यतन भविष्यति अर्थे लुट् लकारः भवति। अनद्यतन भविष्यति इत्युक्ते, अनद्यतन भविष्यति इत्युक्ते तत् कदा इति निश्चितं नास्ति। अनद्यतनम्, अद्यतनं माने अद्य, अद्य इति भवन्तः जानन्ति, अद्यतनम् इति टुडेस् इत्युक्ते प्रेसेंट मध्ये। इदानीं श्वः रात्रौ, अद्य रात्रौ 12वादनपर्यन्तम्, अद्य रात्रौ 12वादनपर्यन्तम् अद्य इति वयं वदामः। इदानीम् आरभ्य पुनः रात्रौ 12वादनपर्यन्तम् अद्यतन भविष्यदस्ति। तदनन्तरं पुनः यद् भवति तद् अनद्यतन भविष्यदस्ति, तद् निश्चितं नास्ति। सामान्यरूपेण यद् अनिश्चित भविष्यत्कालः भवति, अर्थात् कदा इति
निर्णयं कर्तुं वयं न शक्नुमः तादृश भविष्यत्कालं सूचयितुं लुट् लकारः प्रयुज्यते। लुट् लकारः तदर्थं लुट् लकारः भवति न विद्यते अद्यतनं यस्मिन् तद् अनद्यतनम् अनद्यतन भविष्यति अर्थे लुट् लकारः भवति। अनद्यतनमिति उभयत्रापि भवति। अनद्यतनमिति यदा भविष्यकालेपि अनद्यतनं भवति भूतकालेपि अनद्यतनं भवति। भूतकालस्य अनद्यतनमपि वयं पश्यामः। तदेव अद्यतनः इति अहं मध्ये दत्तवान्। यदा वयं गतरात्रौ 12:00 तत्पूर्वं यदस्ति तद् अनद्यतनभूतकालः। यदा अद्य रात्रौ 12:00 तदनन्तरं यः कालः भवति तद् अनद्यतन भविष्यकालः इति कालद्वयं। किं किमस्ति? यदा अद्य इति इदानीं यदा वयं इदानीं ह्यः रात्रौ 12:00 पूर्वम् अनद्यतनभूतकालः, अद्य रात्रौ 12:00 उत्तरं यः कालः भवति सः कालः अनद्यतन भविष्यत्कालः इति अनद्यतन द्वयं भवति। अद्यतन पार्श्वे एक अनद्यतन भूतकालः, एकं तु अनद्यतन भविष्यकालः इति द्विधा भवति। पश्यतु अत्र लुट् लकारस्य एकं प्रयोगं वयं पश्यामः। अद्य रविवासरः बालकः क्रीडति। अद्य रविवासरः बालकः क्रीडति वर्तमानकाल। श्वः सोमवासरः श्वः बालकः विद्यालयं गन्ता इति गच्छति इति क्रियापदं। गच्छति इति क्रियापदस्य भविष्यत्कालः अनद्यतन भविष्यत्कालः गन्ता गन्ता पठिता दृष्टा वक्ता इत्यादि भिन्नभिन्न तस्य। गन्ता इत्युक्ते गमिष्यति इत्यर्थः, परन्तु तस्य कथमस्ति? अनद्यतन भविष्यत्कालं दर्शयति। तत्र अनद्यतन भविष्यत्कालं दर्शयति। गन्ता अनन्तरं गमिष्यति, गन्ता अनन्तरं गमिष्यति, उभयमपि भविष्यकालः एव, परन्तु गन्ता इति अनद्यतन भविष्यकालं दर्शयति, गमिष्यति इति सामान्य भविष्यकालं दर्शयति इति। तर्हि एतस्य भेदं भवन्तः ज्ञातवन्तः इति मन्ये। भवतां कस्यापि अत्र संशयः अस्ति? संशयः नास्ति चेत् वयम् अग्रे गच्छामः। रैट्? अग्रे गच्छामि। आम्, पश्यतु इदानीं लृट् लकारः यदा भविष्यत्कालः द्विधा अहम् उक्तवान्। एकं तु अनद्यतन भविष्यकालः, अपरं तु सामान्य भविष्यकालः। तदेव तत्र उक्तं सामान्य भविष्यत्कालार्थे लृट् लकारस्य प्रयोगः भवति। सामान्य भविष्यत्कालार्थे लृट् लकारस्य प्रयोगः भवति। यदा सामान्य वयम् अस्माकं व्यवहारे तु एतस्य प्रयोगम् अधिकं कुर्मः। एतस्य प्रयोगं वयम् अधिकं कुर्मः। अहं गमिष्यामि, अहं पठिष्यामि, अहम् आगमिष्यामि, तत्र अहं भविष्यामि इत्यादि प्रयोगाः सर्वदा भवन्ति। तत्र पश्यतु अद्यतन भविष्यत्कालार्थे च अस्य प्रयोगः भवति। लौकिके व्याकरणे नियमः एवमस्ति, एवम् एतस्य प्रयोगः एवमेवं करणीयः इति, परन्तु सामान्यतः अद्यतन भविष्यत्कालार्थे अनन्तरम् अनद्यतन भविष्यत्कालार्थे च अस्य प्रयोगः भवति। अद्य रात्रौ वयं रामायणं द्रक्ष्यामः। अद्य रात्रौ वयं रामायणं द्रक्ष्यामः। पश्यति इत्यस्य भविष्यत्काले अयं द्रक्ष्यामः। जूलै मासे वयं स्वग्रामं गमिष्यामः। जूलै मासे वयं स्वग्रामं गमिष्यामः। तत्रापि उभयत्रापि द्रक्ष्यामः, गमिष्यामः। पश्यतु अद्यतन भविष्यकालः, अनद्यतन भविष्यकालः, उभयत्रापि लृट् लकारस्य प्रयोगः भवति। उभयत्रापि प्रयोगं कुर्वन्ति जनाः, तत्र दोषः नास्ति। तर्हि एतदेकवारं वयं पठामः, तदनन्तरम् अग्रे गच्छामः। पठन्तु भवन्तः, लृट् लकारस्य लक्षणं पठन्तु। सामान्य भविष्यत्कालार्थे लृट् लकारस्य प्रयोगः भवति। अद्यतन भविष्यत्कालार्थे अनद्यतन भविष्यत्कालार्थे च अस्य प्रयोगः भवति। राइट। लेट् लकारः, लेट् लकार विषये किञ्चित् उक्तवान्। लेट् लकारस्य प्रयोगः वेदेषु एव भवति, लोके तस्य प्रयोगः न भवति।
लिङ्गलकारस्य ये अर्थाः तेषु एव अर्थेषु अयं लकारः भवति। अर्थात् लेट् लकारस्य अर्थः कः? लिङ्गलकारस्य यः अर्थः भवति स एव अर्थः कस्य भवति? लेट् लकारस्य भवति। यदा उदाहरणं तत्र एकम् उदाहरणं दत्तं, प्रजापतिः उदधिं च्यावयाति इति। यदा लेट् लकारः वदामः किम् इति पृच्छति चेत् तस्य उत्तरं प्रजापतिः उदधिं च्यावयाति इति एकम् उदाहरणं, केवलम् उदाहरणमात्रं दर्शितवान्। अस्माकम् इदानीन्तन अध्ययनस्य विषयः नास्ति। इदानीं लोट् लकारः अत्यन्तं महत्त्वपूर्णः लकारः। तस्य बहवः अर्थाः सन्ति। पश्यन्तु के अर्थाः सन्ति लोट् लकारस्य? विधिः, निमन्त्रणम्, आमन्त्रणम्, आदेशः, सम्प्रश्नः, प्रार्थनम्, आशीर्वादः। लोट् लकारस्य अर्थः। एते वस्तुतः लोट् लकारः भाववाचकः लकारः। लोट् लकारः भाववाचकः लकारः, मूड् दर्शयति। यदा पूर्वम् उक्तं सर्वं कालवाचकः लकारः आसीत्, लोट् लकारः भाववाचकः लकारः अस्ति। नोट् कुर्वन्तु। तर्हि विधि, निमन्त्रणम्, आमन्त्रणम्, अधीष्टः, सम्प्रश्नः, प्रार्थनम्, आशीर्वादः। इदानीम् एकैकं पश्यामः वयं। तत्र एवं प्रथमतः विधि नाम किम्, निमन्त्रणम् इत्युक्ते किम्, आमन्त्रणम् इत्युक्ते किम्, अधीष्टः इत्युक्ते किम् इति वयम् एकैकं पश्यामः। तत्र पश्यतु, एतस्य प्रयोगं पश्यतु। विधिः इत्युक्ते किमस्ति? ज्येष्ठद्वारा कनिष्ठस्य कार्ययोजनं। कश्चन ज्येष्ठः किं कनिष्ठं कार्ये योजयति, तर्हि तद् विधि इत्युच्यते। पश्यतु उदाहरणसह तत्र चित्रे भवान् पश्यतु, तत्र अस्ति चायम् आनय इति बालकं वदति। तत्र विधि अस्ति, तत्र विधि अर्थः अस्ति। लकारः एकः परन्तु भावाः भिन्नाः। लकारः एकः एव अस्ति परन्तु भावाः भिन्नाः। तत्र एकः अर्थः विधि। नेक्स्ट निमन्त्रणम्। किमस्ति निमन्त्रणस्य अर्थः कः? आवश्यके कार्ये कस्यचित् प्रवर्तनम्। आवश्यके कार्ये कस्यचित् प्रवर्तनम्। यदा हे दौहित्र भवान् इह खादतु, निमन्त्रणमस्ति। भवतः गृहं कोऽपि आगच्छति, भवान् आगच्छतु अत्र भोजनं करोतु इति वदति, तद् निमन्त्रणम्। आवश्यके कार्ये कस्यचित् प्रवर्तनं, तद् निमन्त्रणम्। आमन्त्रणम्। अत्र निमन्त्रणम् आमन्त्रणं मध्ये अत्र निमन्त्रणे किञ्चित् बद्धता अस्ति, तत् करणीयमिति अस्ति। आमन्त्रणे तथा नास्ति। भवान् इच्छति चेत् करोतु, न इच्छति चेत् न करोतु इति अस्ति। कामचारानुज्ञा इति वदति। कामचारानुज्ञा। आमन्त्रणं निमन्त्रणम्। आमन्त्रणपत्रिका अपि भवति, निमन्त्रणपत्रिका अपि भवति। यदा विवाहपत्रिका किं भवति? विवाहपत्रिका निमन्त्रणपत्रिका भवति। किमर्थं विवाहपत्रिका निमन्त्रणपत्रिका भवति? तत्र आवश्यकमस्ति, भवतः आगमनम् अनिवार्यम् इति अर्थः। कस्यचित् कार्यक्रमस्य पत्रिका आमन्त्रणपत्रिका भवति। आमन्त्रणपत्रिका इत्युक्ते भवान् इच्छति आगच्छतु, न इच्छति मा आगच्छतु इति। आमन्त्रणं निमन्त्रणम् एतयोः द्वयोः मध्ये अर्थभेदः अस्ति। तर्हि आमन्त्रणस्य संस्कृते किं वदति? कामचारानुज्ञा इति वदति। कामचारानुज्ञा। भवन्तः पठन्तु, अवगन्तुं शक्नोति, भवन्तः एव स्वयं पठन्तु। कामचारानुज्ञा अस्मिन् आवाहने आग्रहः न भवति। आवाहनस्य स्वीकारः करणीयः वा न इति स्वातन्त्र्यं तद् व्यक्तेः भवति। तद् व्यक्तेः भवति। यदि अहं चन्द्रशेखरमहोदयम् एकम् आमन्त्रणं ददामि, तत् चन्द्रशेखरमहोदयस्य इच्छा, आगन्तव्यं वा न वा इति, तत्र भागः स्वीकरणीयः वा इति मम नियमः नास्ति तत्र। तदेव पश्यतु, तत्र यदा भवान् पुनः अत्र आगच्छति तदा मम गृहम् आगच्छतु, भवदिच्छा, आगन्तुमिच्छति आगच्छतु इति तत्र आशयः। अधीष्टः इति अर्थः। अधीष्टः इति सत्कारपूर्वकः व्यवहारः। अधीष्टः इति शब्दस्य कः अर्थः? सत्कारपूर्वकः व्यवहारः। स्वकार्यसिद्ध्यर्थं सत्कारपूर्वकः व्यवहारः भवति। यदा कोऽपि गुरोः समीपं गच्छति,
गुरोः समीपं गत्वा किं वदति? हे गुरो माम् अध्यापयतु, हे गुरो माम् अध्यापयतु। तत्र लोट् लकारः, तत्रत्य लोट् लकारः अधीष्टः, अर्थात् सत्कारपूर्वक अहं वदामि करोतु इत्येव, तत्रापि भवान् पाठयतु इत्येव वदामि, परन्तु तत् पाठयतु इत्यस्य भावः भिन्नः। तत्र अत्यन्तम् आदरेण वयं वदामः, तदेव अधीष्ट इति शब्दस्य अर्थः। तस्मिन् अर्थेपि लोट् लकारः भवति। सम्प्रश्नार्थेपि लोट् लकारः भवति। सम्प्रश्नः नाम मया किं करणीयम् इति विषये संशयं दर्शयति, तत्रापि लोट् लकारस्य प्रयोगः भवति। पश्यतु, एतत् करणीयं वा एतत् करणीयं न वा इति विचार्य निर्धारणं सम्प्रश्नः। यदा उदाहरणं कोऽपि चिन्तयति अहं व्याकरणं पठामि साहित्यं वा, इदानीं भवतां भिन्नभिन्नवर्गाः चलन्ति, अर्थवर्गः, अयनवर्गः इत्यादि। अहं किम् अयनवर्गं गच्छामि अथवा अर्थवर्गं वा इति सम्प्रश्नः। अहम् अर्थवर्गं गच्छामि अथवा अयनवर्गम् इति अयनवर्गः इति, एवं तत्र सम्प्रश्नः, यत्र संशयः। प्रार्थनम् अपरः विषयः, प्रार्थनम् इति याचनाकरणं। प्रार्थनम् इत्युक्ते याचनाकरणं, तत्र तस्मिन् अर्थेपि लोट् लकारः भवति। पश्यतु, भवान् कृपया मे अन्नं ददातु, भवान् कृपया मे अन्नं ददातु, तत्रापि किमस्ति? याचनाकरणम् अस्ति, तत्र प्रार्थनमस्ति। आशीर्वादार्थेपि लोट् लकारः भवति, आशीर्वादार्थेपि लोट् लकारः भवति। पश्यतु, भवतः मङ्गलं भवतु, भवतः मङ्गलं भवतु इत्यर्थे आशीर्वादार्थे भवति। एवम् एतावत् लोट् लकारस्य एते अर्थाः भवन्ति। एकः प्रश्नः। यस्, अदिष्टः प्रार्थनाः इदानीं मध्ये किं भिन्नः? भेदः नाम एकत्र वस्तुतः याचनम् इति अस्ति, याचनम् इति बेगिङ्ग् एकम्, अपरत्र तथा नास्ति, तत्र तादृशभावः नास्ति, तत्र किञ्चित् गौरवभावः अस्ति, भावे भेदः, द मूड् इस् डिफरेंट। एक गुरोः समीपं गत्वा मां पाठयतु इति वदति, एकः मार्गे गच्छति, तस्य समीपं गत्वा मह्यं किञ्चित् धनं ददातु इति वदति। एतयोः द्वयोः मध्ये भावभेदः अस्ति। That is the difference between adhishta and prarthana. Correct. धन्यवादः। That is the difference between adhishta and prarthana. Very good. उभयमपि याचनमस्ति, उभयमपि याचनमस्ति, but the mood is different. एवमस्ति। Right. Yes. In the adhishtah example, कृपया पदस्य आवश्यकं न वा? पश्यतु, कृपया नास्ति, तथा अर्थः लोट् लकारे कृपया इति करणीयस्य आवश्यकता नास्ति। कृपया इति वयं सामान्यतः वदामः, तथा आवश्यकता नास्ति। लकारे एव सः अर्थः अन्तर्भूतः अस्ति, तस्मिन् लकारे कृपया इति अर्थः अन्तर्भूतः अस्ति, तस्य विशेषतया वक्तव्यम् इति नास्ति। कुर्वन्ति अधिकस्य अधिकं फलं, तावदेव। कदाचित् कुर्वन्ति कृपया इति वदन्ति, कदाचित् तद् इंग्लिश् प्रभावः किञ्चित्। यदा इंग्लिश् भाषायां सर्वदा तद् प्लीस् इति कृत्वा वयं वदामः, तद् संस्कृत अनुवादः कृपया इति। वस्तुतः आवश्यकता नास्ति, स लकारः डिफाल्ट् तस्य सः अर्थः अस्ति, कृपया इति। धन्यवादः। भावः सर्वदा पदैः न भवति, सर्वदा कृपया इति पदैः न भवति, अन्तरङ्गे भावः भवति, अन्तरङ्गे भवति। रैट्। अस्माकं विषयः किञ्चित् दीर्घः इति अहम् अग्रे गच्छामि। रैट्, भवतां संशयः उत्तमः, तेन अहम् एतद् अवगन्तुं शक्नोमि, अर्थात् भवन्तः पूर्णं बहु ध्यानेन शृण्वन्ति इति। तद् मम कृते एक किं वदामः, तद् फीड्बैक् अस्ति, योग्यं, सम्यक्। केनापि किञ्चित् एकः सन्देशः प्रेषितः, अहम् एकवारं पश्यामि। ओके, अच्छा, अस्तु।
अस्तु यदा भवतां संशयः अस्ति भवन्तः मध्ये प्रष्टुं शक्नोति चिन्ता नास्ति कारणम् अहं भवतां सर्वेषां मुखम् इतः द्रष्टुं न शक्नोमि किमर्थम् इत्युक्ते मम अर्ध स्क्रीन् मम तद् प्रेसेण्टेशन् मध्ये गच्छति इति कृत्वा अहं केवलं चतुर्णां वा 5 जनानामेव मुखानि अहं पश्यामि अन्ये भवन्तः बैक्ग्रौण्ड् मध्ये सन्ति इति अहं जानामि अग्रे गच्छामि इदानीं भूतकालः भूतकालस्य अहम् अधिकं प्रयत्नं स्लैड् अधिकं बृहदाकारं दर्शयितुं प्रयत्नं कुर्वन् अस्मि तेन कारणेन अन्यथा भवन्तः पठितुं कष्टम् अनुभवन्ति रैट् पश्यतु भूतकालः त्रिधः किं किं भवति परोक्षभूतकालः अनद्यतनः भूतकालः सामान्यः भूतकालः एतस्य कृते काल लकारत्रयं परोक्षभूतकालः वयं पूर्वं दृष्टवन्तः लिट् लकारः अनद्यतनभूतकालः इति ह्यः रात्रौ 12 पूर्वपर्यन्तं ततः पूर्वम् अनद्यतनलकारः तदनन्तरम् अन्य सामान्यतः एक लुङ्लकारः इति सर्वत्र प्रयुज्यते सामान्य भूतकालः लुङ्लकारः इति भूतकालस्य कृते लकारत्रयम् अस्ति इदानीं लङ्लकारस्य कथं वयं तत् पश्यामः इति अनद्यतने भूते अस्य लकारस्य प्रयोगः भवति लङ्लकारस्य प्रयोगः कदा भवति अनद्यतने भूतकाले तत्र अहं तत् चार्ट् द्वारा अहं भवतां पुरतः उपस्थापितवान् अस्मि तत्र रात्रौ 12 ह्यः रात्रौ 12 ततः पूर्वं यत् जातं तदनद्यतनं तदनन्तरं ह्यः रात्रौ 12 इदानीं पर्यन्तं यत् जातं तद् अद्यतनभूतकालः इति अद्यतनभूतकालः इत्युक्ते सामान्यभूतकालः इति सामान्यभूतकालः तर्हि पश्यतु अत्र अनद्यतने भूते किञ्चित् एकवारं पठन्ति भवन्तः अनद्यतने भूते अस्य लकारस्य प्रयोगो भवति अद्यतने भूते याः सम्पन्नाः तत्र अस्य लकारस्य उपयोगः न करणीयः अर्थात् समीपं यत् जातं तत्र न एतत् सर्वं शास्त्रीयं विवरणं परन्तु इदानीं लौकिके प्रयोगे तथा करणीयम् इति तथा न शक्यते अहं जानामि परन्तु शास्त्रपठनकाले एतत् ज्ञातव्यम् इति कृत्वा अहम् उपस्थापितवान् रैट् अग्रे गच्छामः पश्यतु इदानीं किञ्चित् लङ्लकारस्य उदाहरणानि लङ्लकारस्य इत्युक्ते अनद्यतनभूतकालस्य उदाहरणानि पश्यतु ह्यः रात्रौ भवन्तः पठन्तु ह्यः अहं भोजनम् अकरवम् गतसप्ताहे अहं मन्दिरम् अगच्छम् गतमासे रामः एकं ग्रन्थम् अपठत् गतवर्षे पूजा एकं पुस्तकम् अलिखत् सर्वमपि 12 पूर्वतनविषयाः सर्वे विषयाः 12 पूर्वविषयाः अनद्यतन पश्यतु ह्यः रात्रौ अहं भोजनम् अकरवम् एतत् सर्वं रैट् पश्यतु तत्र अत्र लङ्लकारस्य प्रयोगः योग्यः वा इति प्रश्नः तत्र पश्यतु एवमस्ति अद्य प्रातः श्यामः पत्रम् अलिखत् अद्य प्रातः श्यामः फलानि अखादत् तर्हि एतद् योग्यं वा न वा भवन्तः वदन्तु अद्य प्रातः इदानीं पश्यतु समयः दर्शितः अस्ति अहं क्लोक् दर्शितवान् अस्मि समयं भवन्तः पश्यन्तु अद्य प्रातः पादोन 12 तर्हि कथं प्रयोगः भवति अयं प्रयोगः योग्यः वा न वा न रैट् योग्यः न किमर्थम् एतद् अद्यतन अस्ति अनद्यतन न भवति रैट् गुड् इदानीं लिङ्गलकारस्य भेदद्वयं तत्र किं किमस्ति लिङ्गलकारस्य विधिलिङ्ग् इति एकः प्रकारः आशीर्लिङ्ग् इति अपरः प्रकारः लिङ्गलकारस्य इति तदा यदा आहत्य 10 लकाराः तत्र लेट् लकारः वेदे तस्य प्रयोगः नास्ति इति 9 अभवत् परन्तु इदानीं लिङ्गलकारस्य द्विधा भागः तेन कारणेन पुनः एकम् आड् अभवत् पुनः 10 लकाराः रैट् 10 लकाराः पुनः आगताः एकलकारः लुप्तः तत्र वेद इदानीं पुनः आगतः रैट्
एवमस्ति तर्हि अग्रे विधिलिङ्ग् इत्युक्ते किम् अस्ति भवन्तः पठन्तु पूर्णं लोट् लकारस्य अर्थः भवति विधिलिङ्ग् पठन्तु यः लकारः विधिनिमन्त्रण आमन्त्रण आदेश सम्प्रश्न प्रार्थनेषु तेषु भवति सः लकारः विधिलिङ्ग् लकारः इति कथ्यते। सर्वं लोट् लकारस्य डिट्टो केवलं रूपे भेदः अर्थः समानः आशीर्लिङ्ग् केवलम् आशीष तत्र अर्थः भवति एवं भूयात् इत्यादि आशीर्वादार्थः तत्र भवति। यदा विद्यादयः अर्थाः पूर्वं वयं दृष्टवन्तः भवन्तः पश्यतु पठन्तु एकवारं। प्रथमं विधि किमस्ति तत्र भवति मम वस्त्राणि श्लयेत् तत्र कः अर्थः अस्ति विधि अत्र किमस्ति भवान् माम् आध्यापयेत् कः अर्थः स्यात् अधीष्ट रैट् उत्तमं नेक्स्ट् आशीर्लिङ्ग् भवतः शुभं भूयात् भवान् वर्धिशीष्ट इति आत्मनेपदप्रयोगः वर्धते इत्यस्य आशीर्लिङ्ग् वर्धिशीष्ट इति। भवतां भयं न अनुभोक्तव्यम् एतत् सर्वं कालान्तरेण प्रयोगेण भवति। अरे बाप्रे एतत् दृष्ट्वा इतः परम् अहं तथा न चिन्तनीयम्। एतत् सर्वम् अवगमनाय केवलं ज्ञानाय अन्यत् एतत् सर्वं तथा प्रयोगः करणीयः इति तद् तावत् सरलं न। अहमेव स्वयं तादृशप्रयोगान् कर्तुं न शक्नोमि। बहुभ्यः वर्षेभ्यः संस्कृतं पठन् पाठ्यं भवामि एवं भवति तत्। अस्तु अग्रे लुङ्लकारः अहं पूर्वम् उक्तवान् सामान्यभूतः। एकः प्रश्नः भवान् पृच्छतु महोदय। विधिलिङ्ग् उपयोगं स्वल्प मृदु भवति वा लोट् अपेक्षया महोदय व्याकरणशास्त्रे तथा कोऽपि उल्लेखः नास्ति। केवलं भावना अस्ति तत् सर्वम् अस्माकं। तदा भाषायां पाणिनिः अस्माकम् आचार्यः। पाणिनि कुत्रापि विधिलिङ्ग् इत्यत्र किञ्चित् कठिनमस्ति अपरं किञ्चित् साफ्ट् अस्ति इति तथा तादृशविवरणं तु कुत्रापि नास्ति। तत्सर्वं कालान्तरेण अस्माकं मनोभावनाः तावदेव। तथा एवं भावना अस्ति तावदेव अस्ति। अन्यत् तथा शास्त्रे तथा किमपि नास्ति। वेदापि उक्तम् एतद् अस्माकम् एवम् उक्त्वा गच्छेत् इति वदति तर्हि गच्छेत् इति वदति तर्हि तत् किञ्चित् आज्ञा इव दृश्यते। गच्छतु इति वदति किञ्चित् साफ्ट् भवति इति कदापि कुत्रापि तथा अर्थभेदः नास्ति। तद् केवलम् अस्माकम् एका भावना अथवा प्रयोगं कृत्वा मनसि एवम् आगतः विचारः। अन्यत् किमपि तत्र नास्ति। अग्रे रवि महोदय अहं गच्छामि। परन्तु भवतां प्रश्नानां स्वागतं मम महान् आनन्दः। परन्तु भीमपराक्रमः क्षम्यतां भीमपराक्रमः अहम् उक्तवान् न। अहम् आदौ एव भवन्तम् उक्तवान् कालांशत्रये त्रिषु घण्टासु एक महत्त्वपूर्णशास्त्रस्य विवरणमिति भीमपराक्रमः। अहं जानामि भवन्तः अपि भीमपराक्रमिणः अन्यथा अवगन्तुं न शक्नुवन्ति। परन्तु अहं मम प्रेसेण्टेशन् सर्वं भवते ददामि। कापि चिन्ता न करणीया। पश्यतु सामान्यभूतकालार्थे अद्यतनभूते अनद्यतनभूते च अस्य लकारस्य प्रयोगः भवति। अद्यतनभूतकालः इति तत्र पश्यतु। अद्य प्रातः गृहजनैः सह अल्पाहारम् अकार्षम् इति अहम् अकार्षम् इति लुङ्लकारस्य प्रयोगः वर्तमानकाले करोति। लुङ्लकारे अकार्षम् अहम् अकार्षम् इति अकार्षत्।
तत्र पश्यतु अद्य प्रातःकाले श्यामः वार्तापत्रम् अपाठीत् इति प्रयोगः अपाठीत् इति रूपचन्द्रिका इति एकं पुस्तकमस्ति तत् द्रष्टव्यं तत्र एवं रूपाणि तत् द्रष्टुं शक्नुवन्ति लुङ् इदानीम् अनद्यतनः भूतकालः अनद्यतनभूतकालस्य उदाहरणं पश्यतु एकवारं लङ्लकारस्य किं पठन्तु एकवारं भवन्तः गतवर्षे पूजा उद्यानम् अगमत् गतमासे केशवः एकां कथां अलिखित्। इदानीम् अन्तिमः लकारः अस्माभिः चर्चनीयः उक्तवान् लृङ्लकारः भविष्यत्काले लिङ्गलकारस्य निमित्तं स्यात् किंच यदा क्रियायाः स्थितिः गम्यमाना न स्यात् तदा अस्य लकारस्य प्रयोगः भवति। यदा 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 पश्यतु एवमस्ति एतत् अत्र एकम् उदाहरणमस्ति भवती घृतेन अभोक्ष्यत यदि मया सह विवाहम् अकरिष्यत् अर्थात् भवती मया सह विवाहम् अकरिष्यत् भवती घृतेन अभोक्ष्यत घृतेन अभोक्ष्यत इत्युक्ते घृतसहित भोजनं कर्तुं शक्नोति स्म इत्यर्थः। यदा पश्यतु अपरं सामान्यमेकम् उदाहरणं वदामि यदा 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 सुवृष्टिः अभविष्यत् सुभिक्षम् अभविष्यत् सुवृष्टिः अभविष्यत् सुभिक्षम् अभविष्यत् अर्थात् उत्तमवृष्टिः अभविष्यत् तर्हि उत्तमधान्यं भवति स्म इति तद् भविष्यकाले शक्नुमः किञ्चित् भूतकालार्थेपि वयं स्वीकर्तुं शक्नुमः। इदानीम् उत्तमवृष्टिः न अभवत् अनन्तरम् उत्तमफलमपि न अभवत् इति तर्हि अस्य लृङ्लकारस्य प्रयोगः एवं किञ्चित् हेतुमद्भावः इत्युच्यते। तस्य किं भवति हेतुमद्भावः इति भवती विवाहम् अकरिष्यत् उत्तमं घृतसहितं भोजनं कर्तुं शक्ष्यति इत्यर्थः। यदा समये अगमिष्यत् तर्हि यानम् अप्राप्स्यत् यदि समये वयं रैल्वे स्टेशन् गच्छामः विमानस्थानं गच्छामः तर्हि विमानयानं प्राप्नुयात् इति तद् दर्शयितुं हेतुमद्भावं दर्शयितुं सामान्यतः लृङ्लकारप्रयोगः भवति इति। इदानीं सामान्यतः अहम् एवं पश्यामि लृङ्लकारस्य सामान्यतः 10 लकाराणां सामान्यतः अर्थविवरणम् अहं कृतवान्। इदानीं भवतः समयसारिणी अनुसारं भवन्तः जानन्ति वा इति न जानामि परन्तु इदानीं भवताम् 1 घण्टा समाप्तः। तर्हि इदानीं वयम् एवं कुर्मः 10 मिनिट्स् वयं ब्रेक् स्वीकुर्मः। भवतः लॉगआउट करणीयम् इति नास्ति भवन्तः एतद् वीडियो यदि आवश्यकं चेत् ऑफ कृत्वा भवन्तः यदा फ्रेश भवितुम् इच्छन्ति तत् कृत्वा साक्षात् पादोन 8 वादने वयं पुनः उपविशामः। तावत्पर्यन्तम् अहमपि किञ्चित् जलादिकं पिबामि। राइट धन्यवादः। एकनिमेषः यदि भवन्तः अत्रैव उपविष्टाः सन्ति भवन्तः यू कैन चैट भवन्तः परस्परं वार्तामपि कर्तुं शक्नुवन्ति कापि चिन्ता नास्ति। यदि ये बहिर्गच्छन्ति ते बहिर्गत्वा आगच्छन्तु ये अत्र विद्यमानाः सन्ति किञ्चित् भवन्तः परस्परं वार्तालापमपि कर्तुं शक्नुवन्ति। अहम् आगमिष्यामि 10 निमेषाभ्यन्तरे। शिल्पा भगिनी अस्ति वा? शिल्पा भगिनी I think she entered the wrong link ID from yesterday's and it took her somewhere else. So she was messaging me. So I'm just making sure she's there. एवं वा? भवती अत्र नास्ति इति मन्ये। भवती वाट्सएप मध्ये प्रेषितवती सा अन्ये वर्गे अस्ति इति। She was confused.
ह्यः मनोरञ्जनकार्यक्रमाणि कथं प्रचलत्? अहं पूर्णं न योजितवान्, अहं किञ्चित् समयम् एव अहं योजितवान्। आम् अन्ये गणे बहु सम्यक् स्किट्स् कृतवन्तः। I think they had more time. They pre-planned it. Sure. And one thing what we could have done was they all used their setting as their virtual background. Oh, that's something that we could have planned. Yeah, we didn't have much timing to, right? To plan to, Yeah, right. It didn't occur to us. We could have used the background, virtual, the photo itself, the slide itself, we could have used it as virtual background. I did not join until day before yesterday. I lost the email in my junk folder, so I didn't realize this WhatsApp group and everything until day before yesterday. Mm-hmm. So, but ours came out really well too. Yeah, our topic was a bit abstract one. Without the background, it's very tough. We know where we were, but the other people will not understand where exactly we go. Because it's like a movie making rather than a stage drama. You need 3 steps. But given the challenges we had, somehow we managed it, right? No, we did very well because all of us made our own dialogues in the end and added it. It was good. We enjoyed it. We don't know whether others were able to grasp it or not, but we enjoyed it. I know we did get a few laughs. I was watching the gallery view. Yeah, that's the problem. There are hundreds of people where our team is there or not, we don't know. Yeah. And I think the other group 1 was pre-planned. I think they had longer dialogues. I think they did it. I know 1 or 2 people in that group. They had this discussion started 1 week ago, so they prepared very far in advance. And even I was telling Sajeev ji that what the other group, I don't know which group, the newsreader and the reporter, they had their virtual background as their prop setting. Yeah, they made their own. They made their background into their. No, we could have. We had the slides. We didn't think about it. Yeah. See, very recently in my other class, like we did a skit like 2-3 weeks ago, and we had recorded it and we played it, but we did a very good job with background setting and everything, and it came out really well. But in this case, we could not use much of technology too, so that is one of the limitations. So yeah, it's okay. I mean, we enjoyed. That's all we matter. Nothing else matters. Right. Yeah, I think Ruchi Gana didn't get a chance to go yesterday. So if you're free, you can join. That's the upper class. Yeah. Ruchi didn't go yesterday. Yeah. My daughters too, they pulled off a skit in 1 hour. Yeah, so 3 of them friends from SAFL. So they are used to making these skits in an hour. SAFL has a lot of these skits regularly. Yeah. So they started 1 hour before me, and then they even had the title. 1 hour before the time play, and then they even had a title and everything. Nice. Namaste, Sajeev Mahodaya. Sajeev, where are you from? Oh, I am from Columbus, Ohio, Mahodaya. Oh, okay. Columbus. Oh, my cousin is also there. You may know him. Vipin. Have you heard of Vipin? Yeah, Vipin I've heard. Like, I've heard. I'm not very active in the Malayali Association things, but I know him. I know him. I've seen him, and I've. He's my brother-in-law's brother-in-law. Oh, really? I mean, the cousin's brother-in-law. Okay. Hello, Bhagya. Hey, so
the level I was in is not interactive. So they suggested I sit here for one session and see. This No, is more interactive. my kids are complaining the same. Yeah. So they're happy to see you because they were asking me, can we join your class? So I just wanted to see, I don't know, who is the teacher? Can I talk to him? Or? Vijay Kumar Mahodaya. Vijay Kumar Mahodaya. न समयः अस्ति, भवन्तः वार्तां कुर्वन्तु। अहं समयम् इदानीं पश्यन् अस्मि। इतोपि 5 निमेषाः सन्ति। अत्र भवान् केरळतः अस्ति इति मन्ये, सजीव महोदयः। मम मातृभाषा मलयाळमेव। मम मातृभाषा मलयाळमेव। आमां, परन्तु अहं तमिळ्नाडु कन्याकुमारी जिल्लायाम् अस्ति अहम्। एवमेव। सजीव, अहमपि कन्याकुमारी जिल्लायाम् आगच्छति, नागर्कोविल्। अहं तकलमे वस्तुतः ममापि एवमस्ति। अहं बहुभ्यः वर्षेभ्यः एवं प्रवासे अस्मि इति कृत्वा मम मलयाळम् अपेक्षया मम संस्कृतम् इतोपि शुद्धमस्ति। इदानीं मम मातृभाषा मराठी अस्ति। महाराष्ट्रे जीवामि खलु, महाराष्ट्रे 20-21 वर्षाणि जातानि। अहं विश्वविद्यालये अस्मि। तत्र तेन कारणेन मम मलयाळप्रयोगः इति बहु न्यूनः। विजय कुमार महोदय, मम नाम भाग्या। प्राणवर्गतः आगच्छामि। I only completed Parichaya exam in Samskrita Bharati, so I want something interactive. So they suggested I try Arthavarga. I hope you're okay if I join this session. भवती इदानीम् अत्र प्रथमवारम् आगता वा? आम्। चिन्ता नास्ति, मम चिन्ता नास्ति, मम चिन्ता नास्ति। भवत्याः शक्ति अनुसारं भवती भविष्यतु। मम कापि चिन्ता नास्ति। So no problem, you can sit here, no problem. कोऽपि handouts प्रेषयति वा? न handouts किमपि नास्ति। अहम् अत्र दर्शयामि, अहं PPT उपयुज्य वदामि तदेव। यदा मम पाठन उत्तरकाले अहम् अद्य रात्रौ अहं चन्द्रशेखर महोदयाय सर्वं प्रेषयिष्यामि। सः भवते सर्वेभ्यः तद् ददाति। इदानीं रिकार्डिंग् अस्ति वा महोदय? रिकार्डिंग् अस्ति वा? रेकार्डिंग् अस्ति। इदानीमपि रेकार्डिंग् चलति। भवन्तः यद् वदन्ति तत् सर्वं भवन्तः द्रष्टुं शक्नुवन्ति। उपरि रेकार्डिंग् चलति। सर्वं रेकार्ड् भवति, सर्वं रेकार्डिंग् अस्ति। तद् रेकार्डिंग् भवन्तः प्राणवर्ग